सर्वेभ्यो नमो नमः। अहम अस्मि घनश्याम शर्मा, व्याख्याता, राजकीय आचार्य संस्कृत महाविद्यालय अजय मेरुतः। अहम शास्त्री तृतीय वर्षस्य छात्राणां कृते साहित्यशास्त्रस्य द्वितीय प्रश्नपत्रे पाठ्यक्रमे समायोजितं नाटकं महाकवि भवभूतिना विरचितम् उत्तररामचरितस्य कवेः परिचयं कृतित्वं व्यक्तित्वं च भवतां समक्षे प्रस्तौमि। साहित्य द्वितीय प्रश्नपत्रस्य मध्ये उत्तररामचरितं नाटकात् एकः प्रश्नः समागच्छति। प्रश्नः 8 अङ्कात्मकम् अपि भवति अथवा 16 अङ्कात्मकम् अपि वा भवति। अस्मिन् प्रश्ने कवेः जीवनवृत्तं रचनापरिचयम् अधिकृत्य प्रश्नपत्रः छात्राणां कृते परीक्षकः पृच्छति। अस्मात् हेतोः मम इदं व्याख्यानं भवतां कृते उपयोगी भविष्यति इति अहम् आशास्महे। उत्तरे रामचरिते भवभूतिर्विशिष्यते अथवा कारुण्यं भवभूतिरेव तनुते इत्यादयः बहवः सूक्तयः अस्मिन् कविविषये प्रसिद्धाः सन्ति। इमां सूक्तिम् अपि आधृत्य कवि लेखकः परीक्षकः वा प्रश्नं पृच्छति। अस्याः सूक्तेः आश्रयः विशदीक्रियताम् इति। अहम् अस्मिन् एव विषये मम व्याख्यानं भवतां समक्षे प्रस्तौमि। तत्रादौ अहं महाकवि भवभूतिनः विरचितम् उत्तररामचरिते प्रस्तुतं मङ्गलाचरणं प्रस्तौमि। इदं कविभ्यः पूर्वेभ्यो नमो वाकं प्रशास्महे। विन्देम देवतां वाचम् अमृतम् आत्मनः कला। भवभूते कवीन्द्रस्य वाणी कामदुगामता। परमानन्दसहोदर्यां यां तनोति मुदं सदा। महाकवे भवभूतेर् जीवनवृत्तं नाट्यकृतित्वं च विशदीक्रियताम्। श्री उत्तररामचरितं नाटकस्य लेखकः भवभूति कविः कान्यकुब्जेश्वरस्य श्रीमतो यशोवर्मणः आश्रितो महाकवि इति सर्वेषां विदुषाम् एकमत्यम्। महाकविना बाणेन हर्षचरिते महाकविगणना प्रसंगे अस्य अभिधानं न उक्तवान्। अस्मात् कारणात् एषः कवि बाणात् पूर्व जन्मं न अलभत् इति निर्णीयते। अतएव भवभूतेः कवि जन्मकालः 7th ईस्वीयस्य सन्निधोः स्वीक्रियन्ते विद्वद्भिः। एषः महाकविः विदर्भ प्रदेशस्थ पद्मपुर नगर वास्तव्यो आसीत्। अस्य बहवः उपाधयः सन्ति। श्रीकण्ठपद्मलाञ्छनो भवभूति नाम इति अभवत्। अस्य पितामहः भट्टगोपालः, जनकश्च नीलकण्ठः, मातुनाम च जतुकर्णिः, गुरोर्नाम च ज्ञाननिधि आसीत्। अनेन महाकविना 3 नाटकानि विरचितानि संस्कृतसाहित्ये प्राप्यते। प्रथमं मालतीमाधवं, द्वितीयम् उत्तररामचरितं, तृतीयं महावीरचरितं च।
महावीरचरितम् उत्तररामचरितं च नाटकद्वयं रामकथाम् आश्रित्य वर्तेते। व्याकरण न्याय मीमांसादि शास्त्रेषु निष्णात आसीत् एषः, अस्मात् कारणात् एव पदवाक्य प्रमाणज्ञः इति उपाधिना विभूषितः विद्वद्भिः। वेदेषु अपि अस्य अव्याहता गतिः आसीत्। वाग्देवी तस्य वशीभूता आसीत्। एतत् सत्यं तेन महाकविना स्वयमेव उद्घोषितम्। उत्तररामचरितस्य द्वितीयश्लोके यथा स्वयमेव महाकविना उद्घोषितं तत्र यं ब्रह्माणमियं देवी वाग्वसेवानुवर्तते उत्तरं रामचरितं तत्प्रणीतं प्रयोक्ष्यते। एतेन प्रतीयते यत् वाग्देवी सरस्वती तस्य वशीभूता आसीत्, अथवा स सरस्वतेः वरदपुत्रः आसीत्। महाकवे भवभूते करुणरसः प्रसिद्धः अस्ति। करुणरस निस्यन्दकारणात् एषः महाकवि करुणरस उद्रेक आलोक्येव कविकृतिषु कृतिभिः कृतानि कतिपय प्रशंसापद्यानि प्राप्यन्ते। आर्यसप्तशत्यां गोवर्धनाचार्येण अपि भवभूते भारती भूधरसुतयाः गौर्योपमीते। एतत् कृते कारुण्ये ग्रावणो अपि रुदन्ति, अन्येषां तु का कथा। यथा भवभूते सम्बन्धात् भूधर भूरेव भारती भाति। एतत् कृत कारुण्ये किमन्यथा रोदिति ग्रावा। कारुण्ये वर्णने एषः महाकवि कालिदासात् अपि अतिरिच्यते। अतएव उच्यते उत्तरे रामचरिते भवभूतिर्विशिष्यते। भवभूते कृतिषु उत्तररामचरिते एकः श्लोकः मिलति प्राप्यते वा। यथा तृतीय अंके 47तमे श्लोके महाकविना स्वयमेव वर्णितम्। एको रसः करुण एव निमित्तभेदात् भिन्न पृथक् पृथगिव श्रयते विवर्तान्। आवर्तबुद्बुदतरङ्ग मयान् विकारान् अम्बो यथा सलिलमेव हि तत्समग्रम्। इमं श्लोकम् आश्रित्य प्रश्नः समागच्छति, एको रसः करुणः इति सम्यक् व्याख्येयाः। करुणरसप्रवाह परीक्षया परीक्ष्यते चेत् अस्य त्रयं नाटकम् अस्ति, तर्हि तत्र उत्तररामचरितमेव सर्वातिशायि सर्वोत्कृष्टं नाटकं वर्तते इति। यथा अत्र करुणरसः प्रवाहः निस्सन्देहः अस्ति, न तथा अन्यत्र। किं कारुण्यं? करुणरसस्य प्रवाहः एव कारुण्यम् इति अत्र अवधेयम्। भवभूति करुणरसं रसत्वेन एव न अवतिष्ठते, अपितु सर्वेषां रसानां मूलभूतत्वेन करुणमेव एकं रसं मनुते। अन्ये रसा अस्यैव विवर्तरूपेण परिणामरूपेण वा परिणमन्ते, परिवर्तिता भवन्ति। करुणरसस्य महत्त्वम् एतेन एव आतिष्ठते वा यथा मया श्लोकमाध्यमेनैव भवतां समक्षं प्रस्तुतम्। केचित् जनाः
इमां सुक्तिमपि कथयन्ति यत् कारुण्यं भवभूतेरेव तनुते। संस्कृत वाङ्मये करुणरसवर्णनेन भवभूतेः तदेव स्थानं यत् श्रृङ्गाररसवर्णने महाकवि कालिदासस्य है। नाटककार रूपेण द्वयो एव प्रतिस्पर्धित्वं। भवभूति बहिर्दृष्टि एव साकं सूक्ष्म अन्तर्दृष्टिरपि लक्ष्यते। मानवीय मनोभावानां अंतस्थितेः यादृशवर्णनं सुसूक्ष्म मनोवैज्ञानिक विश्लेषण रूपेण भवभूतिना प्रस्तूयते तद अन्यत्र सुदुर्लभम। जगतो विनश्वरतां प्रेक्षं प्रेक्षं जगतो विनश्वरतां प्रेक्षं प्रेक्षं भवभूते कारुण्यप्लुताः रसधाराः प्रसारयति वाह। स रामकथां प्रधानेन सीता परित्यागम् आश्रित्य स्वकीय भावनां मूर्तरूपेण उत्तर रामचरितनाटके उपस्थापयति। महाकवे वाची तादृक् वीर्य यथा न केवलं वृक्ष वनस्पत्यादयः अपितु पर्वतरोदनं क्षमतापि तस्य वाण्यां वाची वा दरीदृश्यते। नीरसो अपि जनः उत्तररामचरितं पठित्वा नूनं बाष्पपूर्णनेत्रो भवति इति निश्चितम्। अत एव कथयन्ति विद्वांसः कारुण्ये भवभूतेरेव तनुते। भवभूतिरचनासु भावानां कौमिलता, हृदयस्पर्शिता, तादात्म्य अनुभूति, संवेदनशीलता च वरिवर्तति। अत एव कारुण्यं भवभूतेरेव तनुते इति तस्य यशो जगीयते कविभिः। दिङ्मात्रं केचन मार्मिकाः भावोद्बोधकाः प्रसङ्गाः नाटके प्रस्तुतं ते अत्र मया भवतां समक्षे प्रस्तौमि। छद्मप्रयोगेन रावणः सीताम् अहरत्। तस्य वियोगे दुःखितस्य दाशरथे रामस्य मनोस्थितिम् अवधार्य दृष्ट्वा विलोक्य पाषाणोऽपि सहजधीरतां मुञ्चन्ति। वज्रस्य अपि मानसं कोमलत्वं प्राप्यते अवाप्नोति वा। यथा अस्मिन् शिखरणी श्लोके प्रथम अंके 28तमे श्लोके अथेदं रक्षोभिः कनकहरिणः छद्मविधिना तथाव्रतं पापैर्व्यतयति यथा क्षालितमपि जनस्थाने शून्ये विकलकरणे रार्यचरिते रपिग्रावा रोदित्यपि दलति वज्रस्य हृदयम् अपि ग्रावा रोदित्यपि दलति वज्रस्य हृदयम्। सीता परित्याग संतप्तस्य रामस्य तादृशी अवस्था अवर्तत यथा पुटपाके कस्यचित् धातुः भवति। अतएव तृतीय अंके प्रथमे श्लोके रामस्य मनोभावनां कविः एवमेव वर्णयति। अनिर्भिन्नो गम्भीरत्वाद् अन्तर्गूढघनव्यथः पुटपाक प्रतीकासो रामस्य करुणो रसः। लोकपवादेन जानकीं परित्यज्य रामः कथमपि धैर्यं न लभते। स पुरान् उपालम्बयन् कथयति यत् न किल भवतां देव्या स्थानं गृहे अभिमतं तत् तृणमिव वने शून्ये त्यक्ता न चाप्यनुशोचिता चिरपरिचितास्ते भावा तथा द्रवयन्ति माम् मिदम् असरणे रद्यस्माभिः प्रसीदते रुद्यते
न केवलम् एतदेव राम परित्यक्ता सीता क्वचित् अरण्ये स्वापदे भक्षिता इति अनुमीयते। रामेण कष्टापन्नाया सीताया वर्णनं कथमिव मनो द्रावयति। यथा त्रस्ते कुरंग विलोल दृष्टे तस्या परिस्फुरित गर्भपरालसाया ज्योत्स्नामयीव मृदुवाल मृणाल कल्पा क्रव्यादभिरंगलतिका नियतं विलुप्ता। क्रव्यादभिरंगलतिका नियतं विलुप्ता। परित्यक्तायाः शोकसंतप्तायाः सीतायाः शरीर लावण्यं विलीनं लुप्तम् अभवत्। सा करुणस्य मूर्ति इव शरीरधारिणी विरह व्यथा इव दीनाहीना क्षीणा च आलक्ष्यते। यथा करुणस्य मूर्तिरथवा शरीरिणी विरह व्यथैव वनम् एति जानकीं। शोक संतप्त चेता मर्म व्यथा हत चेतनः रामः जीवनं निष्फलं कष्टप्रायं दुख दावाग्निदग्धं च गणयति। प्राणा वज्रकीलवत् रामस्य हृदयं रुन्धन्ति। कवि वर्णयति यथा प्रथमे अंके 47तमे श्लोके दुख संवेदनाय एव रामे चैतन्यमाहितं मर्मोपगातिभिः प्राणैर्वज्रं कीलायितं हृदि। शोक विलापौ अश्रुपातश्च जीवन रक्षा साधनानि। यथा जल आप्लावितस्य तटाकस्य सलिल निसरणेन एव सुरक्षा भवति तथैव अश्रुप्रवाह रोदनेन च हृदयस्य कष्टं बहिर्निर्गच्छति हृदयं शान्तिम् अवाप्नोति। यथा पूरोत्पीडे तटाकस्य परिवाह प्रतिक्रिया शोकक्षोभे च हृदयं प्रलापेरेव धार्यते। सीताहरण चित्रदर्शनेन दुःखितस्य विलापं कुर्वतश्च रामस्य अवस्थां वर्णयति कविः। तस्य वाष्प अश्रुप्रवाहं मुक्ताहारेण उपमिमीतेः। अयं तावद्बाष्प त्रुटित इव मुक्तमणिसरोः विसर्पन् धाराभिर्लुटति धरणिं जर्जरकणः निरुद्धोऽप्यावेग स्फुरद अधरनासा पुटतया परेषाम् उन्नेयो भवति चित्रिमाद्वात् हृदयः। शम्भुक वध प्रसंगेन दंडकारण्यं पंचवटीं च प्राप्य जानकी सहवास स्थानं स्मारं दृष्ट्वा अतितमां खिद्यते। रामस्य स्वाभिमानिनः मनोदशाः कीदृशी भवति रामः स्वयमेव श्लोकमाध्यमेन वर्णयति। तत्र यथा चिराद्वेगारम्भी प्रसृत इव तीव्रो विसरस कुतश्चित् संवेगात् प्रचल इव शल्यस्य सकल वृणोरूढग्रन्थि स्फुटित इव हृन्मर्मणि पुनः पुराभूतः शोको
विकलयति मां नूतन इव। पंचवटी दर्शनेन रामस्य दुःखाग्नि उद्दामं प्रज्वलति, मोहश्च रामं सर्वथा आवृणोति। तत्र कवि वर्णयति रामस्य मानसिक स्थितिम् अस्मिन् श्लोके यथा अन्तरलीनस्य दुःखाग्ने अद्योदामं ज्वलिष्यतः उत्पीड इव धूमस्य मोह प्राग्वृणोति माम्। रामस्य संतापजां स्थितिं कथं कवि सजीव रूपेण चित्रयति। तत्र रामस्य हृदयं शोकात् विदीर्यते, परं द्विधा न छिद्यते। मोह आगमे अपि चैतन्यं न उज्जति। शोकः दुःखदेहं न ज्वालयति, न च भस्मसात् कुरुते। विधि मर्म छेदनं विदत्ते, न तो जीवनं प्राणान् अपहरति समापयति च। यथा दलति हृदयं शोकोद्वेगात् द्विधा तु न विद्यते, वहति विकलकायो मोहं न मुञ्चति चेतनाम्। ज्वलति तनुम् अन्तर्दाह करोति न भस्मसात्, प्रहरति विधिमर्मच्छेदी न क्रन्तति जीवितम्। रामः जानकीं सम्बोधयन् स्वीयां हर्षयवेदनां प्रकटयति। समग्रं जगत् अन्धतामिश्रम् इव प्रतीयते, मोहश्च निश्चैतन्यं प्रतयति। किं वा शरणं का वा मम गतिर्भवति। यथा रामः स्वयमेव वर्णयति कथयति च श्लोकमाध्यमेन तृतीय अंके 38तमे श्लोके। हा हा देवी स्फुटति हृदयं ध्वंसते देहबन्धः, शून्यं मन्ये जगद्विरल ज्वालमन्तर्ज्वलामि। सीदन्नन्दे तमसि विदुरो मज्जति वान्तरात्मा, विश्वं मोह स्थगयति कथं मंदभाग्यं करोमि। उत्तर रामचरिते भवभूतिर्विशिष्यते इति सूक्ति अपि प्रश्नपत्रे समागच्छति। तस्य अयं सारः अभिप्रायः संक्षिप्त रूपेण अहं भवतां समक्षे प्रस्तौमि। महाकविरूपेण कालिदासो अतिशयते अन्यान् कवीन्, परं नाटककार रूपेण भवभूति कालिदासस्य प्रतिस्पर्धी वर्तते। उत्तर रामचरिते तु स करुणरसप्रवाहे कालिदासात् अपि अतिरिच्यते। अत एव विद्वांसः कथयन्ति उत्तरे रामचरिते भवभूतिर्विशिष्यते वा इति सूक्तिम् उक्ता प्रसरति। उत्तर रामचरिते भवभूते नाट्यकलाया कवित्वस्य च चरम उत्कर्षः लक्ष्यते दृश्यते। द्वयोः एव कविवर्यो किञ्चित् साम्यं किञ्चित् च वैषम्यम् अवलोक्यते। साम्यस्य दर्शा परीक्षिते सति द्वौ एव सफलो महाकविः नाटककारो च। द्वयोरपि भाषा वशवर्तिनी। स्व अभीष्ट रसवर्णने द्वयोः प्रागल्भ्यं, द्वयोः एव मौलिकत्वं च प्रतिभाविशिष्टत्वं च स हृदयहारिणी विदग्धा च अस्ति। वैषम्यदर्शाः परीक्षिते सति कालिदास कविषु प्रसाद माधुर्य च गुणः दृश्यते। समासानाम् अभावः, दुरुः पदावल्याः परित्यागश्च। परं भवभूतिकृतिषु ओजगुणस्य भूयस्त्वं, दुरुः पदप्रयोगः, समस्ता क्लिष्टा च पदावली प्रतिपदं परिलक्ष्यते। कालिदास शृंगाररसवर्णने चरमोत्कर्षं धारयति, परं भवभूतिः करुणरसप्रवाहे पारंगतः। कालिदास व्यंजनावृत्ति प्रधान, भवभूतिस्तु अभिधावृत्ति प्रधानः।
कालिदासकृतिषु कल्पनारम्यत्वं भवभूतिकृतिषु भावगाम्भीर्यं कालिदासे सरसत्वं सरलत्वं च भवभूतो ओजत्वं प्रौढिश्च कालिदासे नैसर्गिकत्वं भवभूतो आदर्शरूपत्वं च प्रतते कालिदास प्रकृतिवर्णने कोमलं ललितं च पदं पक्षम् आश्रयते भवभूति प्रचंडम कठोरम च पक्षम विशदयति यथा उत्तररामचरिते भयावहानां वनानां ग्रीष्म ऋतौ मध्याह्नस्य च वर्णनं यथा दण्डकवनवर्णने तत्र दृश्यते यतः निष्कुजस्तिमिता क्वचिदपि प्रोच्चण्डसत्त्वस्वनाः स्वेच्छा सुप्तगभीरभोगभुजगः श्वासा प्रदीप्ताग्नयः करुणरस प्रवाहस्तु तथा प्रसरति यथा वर्षा ऋतोः जल ओगः प्रयत्नवारितो अपि स प्रवाह सेतुम् इव यत्नान् विफलीकरोति साधु उच्यते यथा वेल्लोलोला क्षुभितकरुणो जृम्भणस्तम्भनार्थं यो यत्न कथमपि समादीयते तं तमन्तः भीत्वा प्रसरति बलात् कोऽपि चेतो विकार तो यस्येवा अप्रतिहतरयः सेकतं सेतुमोगः इति अनेनैव मया संक्षिप्तरूपेण साररूपेण भवभूतेः काव्यकलावैशिष्ट्यं भवभूतेः कृतित्वं व्यक्तित्वं च अस्मिन् मम व्याख्याने संक्षिप्तरूपेण साररूपेण प्रस्तुतं भवतां समक्षे उत्तररामचरिते यह कोऽपि प्रश्न कविम् आधृत्य अथवा कवि प्रसिद्धि आश्रिता सूक्तिम् आश्रित्य प्रश्नपत्रे समागच्छेत् चेत् छात्राः इमं व्याख्यानं पठित्वा मम अत्र प्रस्तुतं PDF माध्यमेन यत्किञ्चित् मया उक्तं तत् लेखरूपेण लिपिरूपेण प्रस्तुतम् इमम् अवलोक्य पुनः उत्तरपुस्तिकासु लेखनमाध्यमेन सुस्त्रीकृत्य छात्राः अस्य लाभ उपयोगः वा करिष्यति इति अहम् आशास्महे। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् इति।